Om Shri Gurubhyo Namaha. In the earlier episode, we learnt the Prarthana Shloka for all the seven Saptamatas. Now we will learn the individual shlokas of all the Matas. First, Brahmi. From this episode, I am repeating every phrase only twice. If the learners want to change the pattern, please leave your comment below. Now Brahmi. Hamsarudha prakartavya, Hamsarudha prakartavya, Sakshasutra kamandaluhu, Sakshasutra kamandaluhu, Hamsarudha prakartavya, Sakshasutra kamandaluhu, Hamsarudha prakartavya, Sakshasutra kamandaluhu, Shruvam cha pustakam dhakte, Shruvam cha pustakam dhakte, Urdhvahastadvaye shubha, Urdhvahastadvaye shubha, Shruvam cha pustakam dhakte, Urdhvahastadvaye shubha, Shruvam cha pustakam dhakte, Urdhvahastadvaye shubha, Hamsarudha prakartavya, Sakshasutra kamandaluhu, Shruvam cha pustakam dhakte, Urdhvahastadvaye shubha, Hamsarudha prakartavya, Sakshasutra kamandaluhu, Shruvam cha pustakam dhakte, Urdhvahastatvaye shubha, Brahmyai namaha. Maheshwari. Maheshwari prakartavya, Maheshwari prakartavya, Vrishabhasana samsthita, Vrishabhasana samsthita, Maheshwari prakartavya, Vrishabhasana samsthita, Maheshwari prakartavya, Vrishabhasana samsthita, Kapalashula khatvanga, Kapalashula khatvanga, Varada cha chaturbhuja, Varada cha chaturbhuja, Kapalashula khatvanga, Varada cha chaturbhuja, Kapalashula khatvanga, Varada cha chaturbhuja, Maheshwari prakartavya, Vrishabhasana samsthita, Kapalashula khatvanga, Varada cha chaturbhuja, Maheshwari prakartavya, Vrishabhasana samsthita, Kapalashula khatvanga, Varada cha chaturbhuja, Maheshwaryai namaha. Kumararupa kaumari, Kumararupa kaumari, Mayura varavahana, Mayura varavahana, Kumararupa kaumari, Mayura varavahana, Kumararupa kaumari, Mayura varavahana, Raktavastradhara tatvat, Raktavastradhara tatvat, Chula shakti gadadhara, Chula shakti gadadhara, Raktavastradhara tatvat, Chula shakti gadadhara, Raktavastradhara tatvat, Chula shakti gadadhara, Kumararupa kaumari, Mayura varavahana, Raktavastradhara tatvat, Chula shakti gadadhara, Kumararupa kaumari, Mayura varavahana, Raktavastradhara tatvat, Chula shakti gadadhara, Kaumaryai namaha. Vaishnavi Vishnu sadrishi, Vaishnavi Vishnu sadrishi, Garudopari samsthita, Garudopari samsthita, Vaishnavi Vishnu sadrishi, Garudopari samsthita, Vaishnavi Vishnu sadrishi, Garudopari samsthita, Chaturbahuscha varada, Chaturbahuscha varada, Shankha chakra gadadhara, Shankha chakra gadadhara, Chaturbahuscha varada, Shankha chakra gadadhara, Chaturbahuscha varada, Shankha chakra gadadhara, Vaishnavi Vishnu sadrishi, Garudopari samsthita, Chaturbahuscha varada, Shankha chakra gadadhara, Vaishnavi Vishnu sadrishi, Garudopari samsthita, Chaturbahuscha varada, Shankha chakra gadadhara, Vaishnavyai namaha. Varahim tu pravakshami, वाराहीं तु प्रवक्ष्यामि महिषोपरि संस्थितां महिषोपरि संस्थितां। वराहसदृशी घण्टनादा चामरधारिणी वराहसदृशी घण्टनादा चामरधारिणी वराहसदृशी घण्टनादा चामरधारिणी। वाराहीं तु प्रवक्ष्यामि महिषोपरि संस्थितां वराहसदृशी घण्टनादा चामरधारिणी वाराहीं तु प्रवक्ष्यामि महिषोपरि संस्थितां वराहसदृशी घण्टनादा चामरधारिणी। गदाचक्रधरा तद्वत् गदाचक्रधरा तद्वत् दानवेन्द्रविघातिनी दानवेन्द्रविघातिनी गदाचक्रधरा तद्वत् दानवेन्द्रविघातिनी गदाचक्रधरा तद्वत् दानवेन्द्रविघातिनी। लोकानां च हितार्थाय लोकानां च हितार्थाय सर्वव्याधिविनाशिनी सर्वव्याधिविनाशिनी लोकानां च हितार्थाय सर्वव्याधिविनाशिनी लोकानां च हितार्थाय सर्वव्याधिविनाशिनी। गदाचक्रधरा तद्वत् दानवेन्द्रविघातिनी लोकानां च हितार्थाय सर्वव्याधिविनाशिनी गदाचक्रधरा तद्वत् दानवेन्द्रविघातिनी लोकानां च हितार्थाय सर्वव्याधिविनाशिनी। वाराहीं तु प्रवक्ष्यामि महिषोपरि संस्थितां वराहसदृशी घण्टनादा चामरधारिणी गदाचक्रधरा तद्वत् दानवेन्द्रविघातिनी लोकानां च हितार्थाय सर्वव्याधिविनाशिनी। वाराह्यै नमः। इन्द्राणी त्विन्द्रसदृशी इन्द्राणी त्विन्द्रसदृशी वज्रशूलगदाधरा वज्रशूलगदाधरा इन्द्राणी त्विन्द्रसदृशी वज्रशूलगदाधरा इन्द्राणी त्विन्द्रसदृशी वज्रशूलगदाधरा। गजासनगता देवी गजासनगता देवी लोचनैर्बहुभिर्वृता लोचनैर्बहुभिर्वृता गजासनगता देवी लोचनैर्बहुभिर्वृता गजासनगता देवी लोचनैर्बहुभिर्वृता। इन्द्राणी त्विन्द्रसदृशी वज्रशूलगदाधरा गजासनगता देवी लोचनैर्बहुभिर्वृता इन्द्राणी त्विन्द्रसदृशी वज्रशूलगदाधरा गजासनगता देवी लोचनैर्बहुभिर्वृता। इन्द्राण्यै नमः। दंष्ट्रालाक्षीणदेहा च दंष्ट्रालाक्षीणदेहा च गर्ताक्षा भीमरूपिणी गर्ताक्षा भीमरूपिणी दंष्ट्रालाक्षीणदेहा च गर्ताक्षा भीमरूपिणी दंष्ट्रालाक्षीणदेहा च गर्ताक्षा भीमरूपिणी। दिग्बाहुः क्षामकुक्षिश्च दिग्बाहुः क्षामकुक्षिश्च मुसलं चक्रमार्गणौ मुसलं चक्रमार्गणौ दिग्बाहुः क्षामकुक्षिश्च मुसलं चक्रमार्गणौ दिग्बाहुः क्षामकुक्षिश्च मुसलं चक्रमार्गणौ। दंष्ट्रालाक्षीणदेहा च गर्ताक्षा भीमरूपिणी दिग्बाहुः क्षामकुक्षिश्च मुसलं चक्रमार्गणौ दंष्ट्रालाक्षीणदेहा च गर्ताक्षा भीमरूपिणी दिग्बाहुः क्षामकुक्षिश्च मुसलं चक्रमार्गणौ। अङ्कुशं बिभ्रति खड्गम् अङ्कुशं बिभ्रति खड्गं दक्षिणेष्वथ वामतः दक्षिणेष्वथ वामतः अङ्कुशं बिभ्रति खड्गं दक्षिणेष्वथ वामतः अङ्कुशं बिभ्रति खड्गं दक्षिणेष्वथ वामतः। खेटं पाशं धनुर्दण्डं, खेटं पाशं धनुर्दण्डं, कुठारं चेति बिभ्रति, कुठारं चेति बिभ्रति। खेटं पाशं धनुर्दण्डं, कुठारं चेति बिभ्रति। खेटं पाशं धनुर्दण्डं, कुठारं चेति बिभ्रति। अङ्कुशं बिभ्रति खड्गं दक्षिणेष्वथ वामतः। खेटं पाशं धनुर्दण्डं, कुठारं चेति बिभ्रति। अङ्कुशं बिभ्रति खड्गं दक्षिणेष्वथ वामतः। खेटं पाशं धनुर्दण्डं, कुठारं चेति बिभ्रति। चामुण्डा प्रेतगा रक्ता, चामुण्डा प्रेतगा रक्ता, विकृतास्या हि भूषणा, विकृतास्या हि भूषणा। चामुण्डा प्रेतगा रक्ता, विकृतास्या हि भूषणा। चामुण्डा प्रेतगा रक्ता, विकृतास्या हि भूषणा। द्विभुजा वा प्रकर्तव्या, द्विभुजा वा प्रकर्तव्या, कृत्तिका कार्यरन्विता, कृत्तिका कार्यरन्विता। द्विभुजा वा प्रकर्तव्या, कृत्तिका कार्यरन्विता। द्विभुजा वा प्रकर्तव्या, कृत्तिका कार्यरन्विता। चामुण्डा प्रेतगा रक्ता, विकृतास्या हि भूषणा। द्विभुजा वा प्रकर्तव्या, कृत्तिका कार्यरन्विता। चामुण्डा प्रेतगा रक्ता, विकृतास्या हि भूषणा। द्विभुजा वा प्रकर्तव्या, कृत्तिका कार्यरन्विता। चामुण्डायै नमः। दंष्ट्रालाक्षीणदेहा च गर्ताक्षा भीमरूपिणी, दिग्बाहुः क्षामकुक्षिश्च मुसलं चक्रमार्गणौ। अङ्कुशं बिभ्रति खड्गं दक्षिणेष्वथ वामतः। खेटं पाशं धनुर्दण्डं, कुठारं चेति बिभ्रति। चामुण्डा प्रेतगा रक्ता, विकृतास्या हि भूषणा। द्विभुजा वा प्रकर्तव्या, कृत्तिका कार्यरन्विता। चामुण्डायै नमः। दंष्ट्रालाक्षीणदेहा च गर्ताक्षा भीमरूपिणी, दिग्बाहुः क्षामकुक्षिश्च मुसलं चक्रमार्गणौ। अङ्कुशं बिभ्रति खड्गं दक्षिणेष्वथ वामतः। खेटं पाशं धनुर्दण्डं, कुठारं चेति बिभ्रति। चामुण्डा प्रेतगा रक्ता, विकृतास्या हि भूषणा। द्विभुजा वा प्रकर्तव्या, कृत्तिका कार्यरन्विता। चामुण्डायै नमः। ॐ श्रीगुरुभ्यो नमः।